व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि छात्राः सर्वे सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। यस्तरे तत्र वृद्धिरादैच् अनेङ् गुणः इति सूत्राभ्यां क्रमशः वृद्धिपदस्य गुणपदस्य अनुवृत्तिर्भवति को गुणवृद्धि इति सूत्रे इति विचारितं वर्तते। अद्यापि स एव प्रसंगः वर्तते। अत्र भाष्यकारः आक्षिपति यदि तद् अनुवर्तते अदेङ् गुणः वृद्धिश्च इति अदेङ्गां वृद्धिसंज्ञा प्राप्नोति। अर्थात् यदा गुणपदस्य वृद्धिपदस्य अत्र अनुवृत्ति क्रियते तत्र स्वरूपं किं स्यात्? अदेङ् गुणः वृद्धिश्च अनेन अदेङ्गापि वृद्धिसंज्ञा भविष्यति इति भाष्यकारः चिन्तयति। अत्र प्रश्नः भवति, यतोहि पूर्वं वृद्धिरादैच् इति सूत्रम् अनन्तरम् अदेङ् गुणः इति सूत्रम्। तर्हि वृद्धिरादैच् अदेङ् गुणः इत्यत्र आदैचः गुणसंज्ञा स्यात् इति कथनीयं भवेत्। अत्र कथं भाष्यकारः उक्तवान् अदेङ् गुणः वृद्धिश्च इति अदेङ्गां वृद्धिसंज्ञा प्राप्नोति इति तावत् विचारणीयः विषयः अयं वर्तते। एतस्य विषये अत्र विचारितं वर्तते। नागेशभट्टः कथयति आगन्तूनाम् अन्ते निवेशः इति न्यायेन अदेङ् सूत्रे गुणपदोत्तरं वृद्धिपदोपस्थित्या तत्साहचर्येण तत्र सूत्रे स्वरूपपरत्वं तस्य उत्तरत्र योग्यता अर्थपरत्वम्। अर्थात् आगन्तूनाम् अन्ते निवेशः अदेङ् गुणः इत्यस्य अनन्तरं वृद्धिपदस्य अवस्थानं स्यात्। कथं भूतः वृद्धिशब्दः अत्र अनुवृत्तः स्यात्? एतस्मिन् विषये तत्र प्रतिपादितमस्ति। यतोहि पूर्वसूत्रे अर्थात् वृद्धिरादैच् सूत्रे तत्र यः आदैच् वर्तते संज्ञी, तत्र संज्ञी संबन्धाय यादृशः वृद्धिशब्दः अत्र गृहीतः वर्तते तादृशः एव अत्र अनुवर्तते उत्तरसूत्रे। अतएव अत्र अदेङ्गां वृद्धिसंज्ञा प्राप्नोति एव तत्र उक्तं वर्तते। यतोहि वृद्धिशब्दस्य अदेङ् गुणः इत्यस्य अनन्तरं तत्र निवेशः स्यात्। आगन्तूनाम् अन्ते निवेशः इति न्यायः। तेन अदेङ् गुणः वृद्धिश्च इति स्वरूपे सति अदेङ्गां वृद्धिसंज्ञा प्राप्नोति इति प्रतिपादितवान् भाष्यकारः। एतस्य किं समाधानम्? एतत् समाधानं भाष्यकारः वदति सम्बन्धम् अनुवर्तिष्यते। अर्थात्
वृद्धिरादैच अदें गुणः वृद्धिरासै ततः इको गुणवृद्धि। पूर्वं वृद्धिरादि इति सूत्रं वर्तते, अनन्तरम् अदें गुणः इति सूत्रं वर्तते। अत्र अनन्तरं तत्र इको गुणवृद्धि इति सूत्रं वर्तते। अत्र वृद्धिरादैच इति वाक्यात् अदें गुणः इति वाक्यात् च क्रमशः गुणपदस्य वृद्धिपदस्य गुणपदस्य अत्र अनुवर्तनं भवति। यथा पूर्वम् उक्तं तत्र आगन्तूनां पश्चात् निवेशः इति कृत्वा अत्र गुणस्य अनन्तरं वृद्धिशब्दस्य निवेशः वर्तते। अत एव तत्र गुणवृद्धिशब्दाभ्याम् इत्युक्तमस्ति। तो तेन अत्र गुणवृद्धिग्रहणम् अनुवर्तते। अथ च तत्र यद्यपि एक योग निरिष्टानां सही प्रवृत्ति सही निवृत्ति रीत्या संपूर्णस्य वृद्धिरादैच इति पदस्य इति वाक्यस्य अदें गुणः इति वाक्यस्य तत्र अनुवृत्तिः स्यात्, किन्तु भाष्यकारः कथयति आदैजदें ग्रहणं निमित्तं केवलं गुणवृद्धि ग्रहणम् एव अनुवर्तते। कथम् अनुवर्तते? तत्र उच्यते पूर्वे संबंधम् अनुवर्तिष्यते। अत्र संबंध शब्दः संबध्यते इति संबद्धः एव रूपेण भावे घः प्रत्ययः नास्ति, अपितु संबध्यते यत् तत् संबंधम् एवं रूपेण संपूर्वक बद्धिधातोः अत्र कर्मणि घः प्रत्ययः वर्तते। अतएव अत्र नपुंसक निर्देशः वर्तते, संबंधम् अनुवर्तिष्यते। अर्थात आदैच ग्रहणं संबंधं वृद्धिग्रहणम् अत्र अदें गुणः इत्यत्र अनुवर्तते। अतः तत् वृद्धिपदं कीदृशम् आदै संबद्धं वर्तते, तेन अदें गुणः इत्यत्र तस्य संबन्धः न भविष्यति। एवमेव तत्र अदें संबद्धं गुणपदं तत्र अनुवर्तते। एवं रूपेण परस्पर गुणवृद्ध्योः तत्र संबन्धः न भविष्यति। अनयोः तत्र उत्तरसूत्रे अर्थात् इको गुणवृद्धिसूत्रे तस्य अनुवृत्तिः भविष्यति। एवं रूपेण समाधानं तत्र दत्तं वर्तते। वस्तुतः यत्र स्वरितत्व प्रतिज्ञानं भवति तस्यैव अनुवृत्तिर्भवति, अन्यस्य न वृत्तिर्भवति इति स्वरितेनाधिकारके सूत्रे प्रतिपादितमस्ति। तेन वृद्धिरादैच इत्यत्र केवलं वृद्धिपदे स्वरितत्व प्रतिज्ञानं भवति। एवं वृद्धि गुण तत्र अदें गुण इत्यत्र गुणपदे स्वरितत्व प्रतिज्ञानं भवति। अस्मात् हेतोः वृद्धिरादैच इति तत्र आदै संबंधं यत् वृद्धिपदम् अदें संबद्धं यत् गुणपदं तदेव अत्र अनुवर्तते इति भास्करस्य कथनमस्ति। पुनः तत्र द्वितीयं समाधानम् अत्र ददाति। अथवा मण्डूकगतयो अधिकाराः यथा मण्डूकाः उत्प्लुत्य गच्छन्ति तदवद अधिकाराः। तो मण्डूकगतयः अधिकाराः भवन्ति। अर्थात् अत्र वृद्धिपदं तत्र अदें गुणः इति सूत्रम् उत्प्लुत्य तत्र इको गुणवृद्धि इति सूत्रे अनुवर्तते। तत्र अदें गुण इत्यस्य सम्बन्धः एव न भवति। तर्हि अदेंगां वृद्धिसंज्ञा इत्यस्य यत् कथनं वर्तते तत् कथनस्य निराकरणं स्वतः एव भवति। एवं रूपेण समाधानम् अत्र दत्तम्। अत्र एवमेव अपरमपि एकं समाधानं वर्तते एकदेशरूपेण। अथवा एक योगः करिष्यते वृद्धिरादैजदें गुणः ततः इको गुणवृद्धिः। अतः एक योगे अनुवृत्तिर्न भवति। यदा वृद्धिरादैजदें गुणः इति एकः योगः स्यात् तर्हि वृद्धिशब्दस्य अदें गुणः इत्यत्र अनुवृत्तिरेव न स्यात्। फलतः
अत्र तादृशः उपस्थापितः यः दोषः अदेङ्गुणः वृद्धिश्चेत् इति अदेङां वृद्धिसंज्ञा प्राप्नोति इत्यत् कथनं वर्तते सः दोषः अत्र न प्रवर्तते इति अपरं समाधानम् अत्र दत्तं वर्तते। अत्र वृद्धिराजैदेङ्गुणः इति एकं वाक्यं सम्पद्यते। यदा एकं वाक्यं सम्पद्यते तदा आदैश् एतस्य वृद्धिसंज्ञा भवति, अदेङ् इत्यस्य गुणसंज्ञा भवति इति ज्ञानं कथं स्यात् यदा एकं वाक्यं स्यात्। तो अत्र उच्यते तत्र एतस्य व्याख्यानविषये इत्थं वक्तुं शक्यते यदा अस्माभिः ज्ञानं क्रियते तत्र आदैच् इत्यस्य वृद्धिसंज्ञा भवति, अदेङ् इत्यस्य गुणसंज्ञा भवति, एवं रूपेण भवति क्रिया प्रत्येकं पृथक् पृथक्तया सम्बध्यते इति वक्तुं शक्यते। अथवा इत्यपि भवितुमर्हति यत् आदैच सम्बद्धा वृद्धिसंज्ञा, अदेङ् सम्बद्धा गुणसंज्ञा। तो एवं रूपेण तत्र आदै सम्बद्धा वृद्धिसंज्ञा ज्ञेया, अदेङ् सम्बद्धा गुणसंज्ञा ज्ञेया। एवं रूपेणापि यदा व्याख्यानं क्रियते तर्हि वृद्धिसंज्ञायाः अदेङ् एतैः सम्बन्धः न भवति, एवं रूपेण कश्चन विचारः कर्तुं शक्यते। एतस्मिन् विषयेपि तत्र किमपि अकथयित्वा एव भगवान् भाष्यकारः चतुर्थं समाधानमत्र प्रयच्छति। अन्यवचनात् चकाराकरणाच्च प्रकृतापवादो विज्ञायते, यथा उत्सर्गेण प्रसक्तस्य अपवादः बाधकः भवति, अन्यस्याः संज्ञायाः वचनात् चकारस्य च अनुकर्षणात् अर्थस्य अकरणात् प्रकृतायाः वृद्धिसंज्ञायाः गुणसंज्ञा बाधिका भविष्यति, यथा उत्सर्गेण प्रसक्तस्य अपवादः बाधको भवति। एवं रूपेण चतुर्थं समाधानं। तो अन्यत वचनात् चकार अकरणाच्च, यतो हि वृद्धिरादैच इति एकं वाक्यम्, अदेङ्गुणः इति द्वितीयं वाक्यम्, पृथक् पृथक्तया तत्तद् वाक्यं वर्तते। अत्र चकारस्यापि विधानं न भवति, यथा अत्र एवं रूपं चेत् स्यात् वृद्धिरादैच् अदेङ्गुणश्च, तर्हि तत्र आदैच् इत्यस्य गुणसंज्ञा अपि स्यात् इति वक्तुं शक्यते। किन्तु एवं नास्ति, पृथक् पृथक्तया एव वाक्यं वर्तते। अतः भगवान् भाष्यकारः प्रतिपादयति अन्यवचनात्, अर्थात् पृथक् पृथक् वचनात् चकार अकरणाच्च। तो चकारस्य करणं न वर्तते, तर्हि किं जायते? प्रकृतापवादः विज्ञायते, अर्थात् वृद्धिसंज्ञायाः अपवादिका भवति अत्र गुणसंज्ञा। यथा तत्र सर्वत्र दृश्यते यत् उत्सर्गेण प्रसक्तस्य अपवादः बाधकः भवति, सर्वत्र दीयते। यदा तत्र या दीर्घसंज्ञा वर्तते सा दीर्घसंज्ञा तत्र यणः अपवादिका भवति, तत्र गुणसन्धिः तत्र अवादत्वेन बाधते, यण् सन्धिं दीर्घसन्धिः यः भवति। एवं रूपेण तत्र गुणसन्धिमपि बाधते अपवादत्वात्, यतो हि दैत्य धन अरिः इत्यत्र अवर्णाद्धचि परे पूर्वपरयोः गुण एकादेशस्य अकारस्य गुणस्य तत्र सम्प्राप्ति संजायेत। तत्र गुण विधिम् अपवादत्वेन प्रवाद्य तत्र दीर्घसन्धिः संजायते। एवं रूपेण अत्रापि वृद्धिसंज्ञायाः अपवादिकत्र गुणसंज्ञा भविष्यति, अतः अत्र दोषः न भवति।
एतस्य तत्र स्पष्टीकरणमपि विदधाति भगवान् भाष्यकारः। अन्यस्याः संज्ञायाः वचनात् चकारस्य च अनुकर्षणात् अर्थस्य अकरणात् प्रकृतायाः वृद्धिसंज्ञायाः गुणसंज्ञा बाधिका भविष्यति। तो अन्यस्याः संज्ञायाः वचनात् अर्थात तत्र गुणसंज्ञा भिन्ना वृद्धिसंज्ञा भिन्ना तत्र यतो हि अन्यस्याः संज्ञायाः वचनम् अत्र वर्तते भिन्नतया अनेन ज्ञायते येन वाक्येन येषां संज्ञिनां या संज्ञा विधीयते तेषां संज्ञिनां काचन अन्या संज्ञा न भवितुमर्हति एवं रूपेणापि ज्ञायते। तो अन्यस्याः संज्ञायाः वचनात् चकारस्य च अनुकर्षणार्थस्य अकरणात् अत्र चकारकरणं चेत् स्यात् तर्हि आदैचः अनुकर्षणं गुणसंज्ञायां भवेत्। तेन आदैचाम् अथ च अदेङाम् अत्र गुणसंज्ञापि भवितुमर्हेत्। किन्तु अनुकर्षणार्थः यः चकारः तस्य अत्र उपयोगः नास्ति, प्रयोगः नास्ति। तेन प्रकृता या वृद्धिसंज्ञा वर्तते गुणसंज्ञा तस्य बाधिका भविष्यति। यथा उत्सर्गेण शास्त्रेण उत्सर्गेण प्रसक्तस्य कार्यस्य अपवादः तत्र बाधकः भवति एवं रूपेण अत्र व्याख्यानं सञ्जातम्। अनेन किं स्पष्टं भवति अत्र यतो हि इयं गुणसंज्ञा वृद्धिसंज्ञायाः बाधत्वेन बाधिका भवति अतः स्वतन्त्रतया आदैचां वृद्धिसंज्ञा भवति अदेङाम् अत्र गुणसंज्ञा भवति अनेन ज्ञायते। एवमेव पञ्चमं समाधानम् अत्र दत्तं वर्तते। अथवा वक्ष्यत्येतत् अनुवर्तन्ते च नाम विधयः न च अनुवर्तनादेव भवन्ति किं तर्हि यत्नात् भवन्ति। एतस्य किं तात्पर्यम्? अर्थात् अनुवर्तन सिद्धान्तः यः वर्तते सः तत्र द्विविधः। एकः मण्डूकप्लुतिन्यायेन यस्य व्याख्यानं तत्र जातं पूर्वमेव, अपरश्च तत्र अनुवर्तनम् अपरञ्च भवति तैलधारावत् अविच्छिन्नरूपेण। सर्वत्र तस्य तत्र अनुवर्तनं जायते, किन्तु यत्र तस्य अनुवर्त्यमानस्य पदस्य उपयोगिता भवति तत्रैव अनुवर्त्यमानं पदं तस्मिन् सूत्रविशेषे सम्बध्यते, अन्यत्र न सम्बध्यते। तो संबंधन तादृश संबंध विधानमेव यत्नः। अत्र भवतु नाम वृद्धिपदस्य अदेङ गुणः इत्यस्य अनुवर्तनं तथापि तत्र तथा संबंधस्य यत्नः न क्रियते यतो हि तत्र तस्य आवश्यकता एव नास्ति। तस्माद् हेतोः वृद्धिपदस्य तत्र सम्बन्धः न जायते, आदैशब्दस्य सम्बन्धः न जायते। अतएव उक्तमत्र वर्तते अनुवर्तन्ते च नाम विधयः न च अनुवर्तनादेव भवन्ति। अर्थात केवल अनुवर्तन मात्रेणैव तत्र तस्मिन् अर्थे तस्मिन् सूत्रविशेषे तस्य अर्थत्वेन अर्थबोधकत्वेन तस्य तत्र सम्बन्धः न भवति। किं तर्हि यत्नः तत्र क्रियते। एवमेव अत्रापि वृद्धिग्रहणं यद्यपि अदेङ गुणः इत्यत्र अनुवर्तमानं वर्तते, किन्तु तत्र यत्नः एतादृशः क्रियते यत् वृद्धिशब्दस्य अदेङिः अपि सम्बन्धः स्यात्। अतः किन्तु इको गुणवृद्धि इति सूत्रे तत्र गुणवृद्धिग्रहणस्य यत्नः भवति, यतोहि तत्र तस्य अर्थविधाने तयोः पदयोः आवश्यकता वर्तते। तस्माद्धेतोः तत्र तादृशः यत्नः क्रियते, तेन यत्नविधानेन सः अर्थः तत्र निष्पद्यते। एवं रूपेण पञ्चमं समाधानं जातम्। अत्र षष्ठमपि समाधानं वर्तते। अथवा उभयं निवृत्तं तद अपेक्षिष्यामहे। अत्र अपेक्षा भवति। उभयं निवृत्तम् इत्यस्य किं तात्पर्यम्? उभयं निवृत्तम् इत्यस्य स्वरूपं वर्तते, अर्थात
वृद्धिरादैच अदेङ्गुणः इति उभयोः सूत्रयोः यत् पृथक्तया वर्तते वृद्धिराज इत्यत्र आदैच इत्यंशः अदेङ्गुणः इत्यत्र अदेङ् इत्यंशः अनयोः अंशयोः अत्र निवृत्तिर्भवति अर्थात स्वरितत्व प्रतिज्ञा केवलं वृद्धिपदे गुणपदे एव वर्तते फलतः तयोरेव अपेक्षा वर्तते अतः इको गुणवृद्धि इति सूत्रे केवलं वृद्धिपदस्य केवलं गुणपदस्यैव सम्बन्धः भवति उभयं निवृत्तम् इत्यस्य एतदेव तात्पर्यं यत् आदैच ग्रहणम् अदेङ् ग्रहणम् इति उभयोः निवृत्तिः अत्र भवति यतो हि गुणवृद्धिग्रहणं स्वरितत्व प्रतिज्ञाबलात् केवलं तयोरेव अपेक्षा भवति अतएव तत् अपेक्षिष्यामः तद् अर्थात् केवलं वृद्धिपदं केवलं गुणपदम् एव तत्र अपेक्षितं भवति तत्र तो यस्य अपेक्षा भवति तस्यैव अत्र सम्बन्धः भवति यस्य अपेक्षा न भवति तस्य सम्बन्धः न भवति एवं रूपेण अत्र अनुवृत्ति विषये भगवता भाष्यकारेण षट् पक्षाः समुपस्थापिताः प्रथमः पक्षः वर्तते सम्बन्धम् अनुवर्तिष्यते अर्थात अत्र यथा पूर्वम् उक्तम् अस्माभिः अत्र सम्बन्धशब्दः कर्मणि घे प्रत्ययान्तः अस्मात् धेतोः अत्र वृद्धि तत्र आदैच ग्रहण सम्बद्धं वृद्धिपदम् अदेङ् एवं रूपेण तत्र अदेङ् ग्रहण सम्बद्धं तत्र गुणपदम् इत्येव अनुवर्तते अतः तत्र सम्बन्धः न भवति एवं रूपेण तत्र प्रतिपादितं द्वितीयः तत्र वर्तते मण्डूकप्लुति न्यायेन मण्डूकगतैव अधिकारः एवं रूपेण तत्र प्रतिपादितं तेन वृद्धि पदं स्वतन्त्रतया गुणवृद्धि इति सूत्रे उत्प्लुत्य तत्र सम्बध्यते गुणपदं तु साक्षात् सम्बध्यते एवं रूपेण तत्र विधानं जातम् एवमेव तृतीयः पक्षः योग एक योगः करिष्यते इति रूपेण कथितं वर्तते एवं चतुर्थः पक्षः अपवादपक्षः अवादत्वेन तस्य कथनं वर्तते पंचमः पक्षः यः वर्तते तत्र न च अनुवर्तनात् भवन्ति किन्तु यत्नात् भवन्ति यत्र यत्नः तादृशः न क्रियते षष्ठः पक्षः उभयं निवृत्तं वर्तते एते पक्षाः कथम् उपस्थापिताः इति पूर्वं विचारः करणीयः यतो हि यदा एकेनैव समाधानेन सर्वं भवितुमर्हति तर्हि एते षट् पक्षाः कथम् उपस्थापिताः वर्तन्ते इति इत्यपि कश्चन तत्र प्रश्नः भवितुमर्हति तत्र आक्षेपः वर्तते यदि तद अनुवर्तते अदेङ्गुणः वृद्धिसे इति अदेङ्गां वृद्धिसंज्ञा प्राप्नोति इति आक्षेपः तस्य समाधानं षट् समाधानानि तत्र उक्तानि सन्ति तत्र एतेषां षट् समाधानानां का आवश्यकता एकः एव पक्षः स्यात् सम्बन्धम् अनुवर्तिष्यते वा मण्डूकप्लुतिन्यायेन वा एकयोगेन वा तत्र अपवादपक्ष आदाय वा अथवा तत्र यत्नं वा अथवा उभयं निवृत्तम् एव रूपेण तत्र किमपि एकं समाधानं स्यात् तत्र षट् पक्षाः कथम् उपस्थापिताः इत्यपि अयमपि विषयः विचारणीयः वर्तते वस्तुतः सम्बन्धम् अनुवर्तिष्यते इति यत् समाधानम् अत्र वर्तते तत्र स्वरितत्व प्रतिज्ञानेन अदेङ् ग्रहणात् आदैच इत्यपि निवृत्तम् इत्यर्थः एतस्य स्वरूपम् आगच्छति यद्यपि तथापि आदैच पदमपि तत्र आगच्छति
अर्थात संपूर्णं सूत्रम् आगच्छति एवं रूपेण तस्य निवृत्तिर्नैव जायते। अतएव मण्डूकप्लुत्या केवलं तत्र वृद्धिपदस्य अनुवृत्तिराश्रिता, किन्तु मण्डूकप्लुति न्यायः अपि तत्रैव प्रवर्तते। यदा कश्चन अन्यः विचारः तर्कसङ्गतः न भवितुमर्हति समाद्धेतोः, अत्र मण्डूकप्लुति न्यायोऽपि तत्र निराकृतः भवति। तृतीयः पक्षः यः वर्तते, एक योगः करिष्यते, किन्तु एक योगः एवं रूपेण भगवता सूत्रकारेण न कृतः वर्तते। पृथक् पृथक्तया योगः वृद्धिराज इति पृथक् योगः, अदेङ्गुण इति पृथक् योगः। अतएव तत्र तत्तत् सूत्रं तत्तत् संज्ञा विशेषं बोधयति। एवं रूपेण तादृशः विचारः न करणीयः इत्यपि सूच्यते। अथवा अत्र अपवादपक्षः यः कृतः वर्तते, यत् उत्सर्गेण प्रसक्तस्य अबाधः बाधकः भविष्यति, यतो यत्र चकारकरणं नास्ति, अतः वृद्धि तत्र आदैचां गुणसंज्ञा न प्राप्नोति इति वक्तुं शक्यते। अयमपि पक्षः कश्चन उचितः वर्तते, किन्तु अत्र तथा तत्रैव तदैव स्यात् यदा तत्र आदैचां तत्र गुणसंज्ञा विधानं प्राप्तं स्यात्। पृथक् पृथक् वाक्यस्य सत्त्वात् आदैचामेव वृद्धिसंज्ञा भवति, अदेङामेव गुणसंज्ञा भवति। अतः अत्र उत्सर्गापवादपक्षः अपि नास्ति। उत्सर्गापवादपक्षः कुत्र भवति? यत् सामान्यं सूत्रं विशिष्टं च सूत्रं भवति। यथा कर्मण्यण् इति तत्र सामान्यं सूत्रं वर्तते, आतोरुपसर्गकः इति तत्र विशिष्टं सूत्रं वर्तते। अतः अत्र कर्मण्यण् सूत्रस्य बाधकं भवति, आतोरुपसर्गे कः इति सूत्रं तत्र बाध्यबाधकभावः वर्तते। यतोहि बाध्यबाधकभावः तत्र अपवाद उत्सर्गापवादपक्षः तत्रैव वर्तते, यत्र एकं सामान्यनियमः भवति, एकः सामान्यनियमः भवति, अपरस्य तत्र विशेषनियमः भवति। अत्र तादृशी स्थितिः नास्ति, उभयोः स्थितिः समाना वर्तते। वृद्धिरादेः सूत्रमपि वृद्धिसंज्ञामेव केवलं विदधाति, एवमेव अदेङ्गुणः केवलं तत्र गुणसंज्ञामेव विदधाति। तस्माद्धेतोः अत्र तादृशः उत्सर्गापवादपक्षोऽपि न भवितुमर्हति। एवमेव यत्नाद् भवति इति यत् उच्यते, तत् एतत् यत् कथनं वर्तते, यत्नाद् भवति, अनुवर्तनं भवति सर्वत्र, किन्तु यत्नाद् भवति। यत्नाद् भवति इति वक्तुं शक्यते कदाचित्, किन्तु अनुवर्तनसिद्धान्तः यः वर्तते, यस्य अनुवर्त्यमानपदस्य यस्मिन् सूत्रे अनुवर्तनं भवति, तस्य पदस्य तथार्थ विधाने आवश्यकता संजायते। तस्माद्धेतोः तत्र तस्य अनुवर्तनं भवति। चेत् तस्य आवश्यकता नास्ति, तर्हि तत्र अनुवर्तनं न भवति। तादृशः यत्नः क्रियते इत्यस्य तात्पर्यमेव यत्र तथार्थ तत्पद घटितार्थ विधानस्य आवश्यकता यस्मिन् सूत्रे वर्तते, तस्मिन् सूत्रे तस्य पदविशेषस्य तत्र अनुवर्तनं क्रियते, अन्यथा न क्रियते। यतोहि अधिकारविषये तादृशी स्थितिः भवति, अनुवर्तनविषये एवं नास्ति। अतएव तत्र सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इत्यस्य तात्पर्यमेव तादृशं वर्तते। यत्र च तत्पदं तथार्थविधानाय अपेक्षितं भवति, तत्रैव तस्य अर्थविधानाय, तस्य सूत्रविशेषस्य अर्थविधानाय तत्र तस्मात् तत्पदघटितसूत्रात् तत्पदम् अनुवर्तते इति सिद्धान्तः। अतएव एतान् सर्वान् पक्षान् निराकृत्य भगवान् भाष्यकारः उभयं निवृत्तम् इति कथितवान्। उभयं निवृत्तम् इत्यस्य तात्पर्यमेव वर्तते। अर्थात्
यत्र स्वरितत्व प्रतिज्ञानं भवति सह एव अंशः सूत्र विशेषे अनुवर्तते तद्भिन्नं यत्किमपि तत्र अंग विशेष तत्र अंगम भवति तस्य अनुवर्तनं न जायते एवं रूपेण उभयं निमित्तम् इत्यस्य तात्पर्यम्। यतो हि तत्र अधिकारस्य दुविधा भवति, शास्त्रीयः अपि भवति लौकिकः अपि भवति। अत्र अन्तिमः यः लक्षणः या अन्तिमः यः पक्षः वर्तते उभयं निवृत्तम् इति तदपेक्षिष्यामहे एवं रूपः पक्षः यः वर्तते सः लौकिकापेक्षा अत्र अयं पक्षः उपस्थापितः। पंचमः पक्षः यः वर्तते सः द्वितीयः यः पक्षः मण्डूकप्लुति न्यायस्य तस्यैव अत्र विस्ताररूपः वर्तते। एवं तृतीयः पक्षः एकदेशिनः वर्तते, यतो हि एकदेशिनः यः पक्षः भवति सः तत्र तर्कसङ्गतं सः पक्षः तर्कसङ्गतः न भवति इति कृत्वा सः उपेक्षितः वर्तते। एवं अत्र षष्ठः यः पक्षः लौकिकः स एव अत्र अपेक्षितः वर्तते। यद्यपि शास्त्रीय अधिकारेपि अपेक्षालक्षणत्वम् अत्र स्वीकर्तुं शक्यते, तथापि अत्र अन्तिमः पक्षः स एव पक्षः ज्ञायान्। अतएव उद्योतकारः एतस्य समाधानं वदति। एवमेव तत्र प्रदीपकारोऽपि तथा कथयति अपेक्षालक्षणं लौकिकम् अधिकारम् आश्रयते। अपेक्षा यस्य अपेक्षा भवति तस्यैव अधिकारः भवति। समुदायस्य च अपेक्षायाम् एवं तत्र न भवितुमर्हति। अतएव अत्र केवलं पदविशेषस्यैव ज्ञानं भवति। पदविशेषस्यापि तत्र अपेक्षा कथं भवति स्वरितत्व प्रतिज्ञाभावात्। अतएव अत्र कथयति नागेशभट्टः स्वरित लिंगानासंगेन अननुवृत्तिरेव निवृत्त्यर्थः। यतो हि यस्मिन् अंशे स्वरितत्व प्रतिज्ञानं वर्तते स एव अंशः अनुवर्तते। अत्र स्वरितत्व प्रतिज्ञानं केवलं वृद्ध्यंशे गुणांशे वर्तते, अतः तयोरेव अत्र अनुवृत्तिर्भवति। तद्भिन्नं भिन्नः यः अंशः आदैच रूपः अदेङ् रूपः सः अंशः अत्र न अनुवर्तते। एवं रूपेण तत्र एते विद्वांसः टीकाकाराः अत्र समाहितवन्तः। अनेन ज्ञायते यत् वृद्धिरादैच इति सूत्रे यद् वृद्धिपदं तत्र स्वरितत्व प्रतिज्ञानं वर्तते, अथ च तत्र अदेङ् गुणः इति सूत्रे केवलं गुण अंशे एव स्वरितत्व प्रतिज्ञानं वर्तते। अतः तयोरेव पदयोरेव केवलं प्रवृत्तिर्वर्तते। अथ च तत्र वृद्धिपदं केवलं वृद्धिपदस्यैव बोधकम् आदैच बोधकं नास्ति। अतएव उभयं निवृत्तं तस्य किं तात्पर्यम्? अर्थात वृद्धि शब्दः गुण शब्दः केवलं वृद्धि शब्दस्य गुण शब्दस्यैव वाचकः वर्तते। गुण तत्र वृद्धि शब्दः आदैच इति इत्यस्य वाचकः नास्ति। गुण शब्दः तत्र अदेङ् इत्यस्य वाचकः नास्ति। उभयं निवृत्तं तस्य तात्पर्यं तत्र आगच्छति। यतो हि केवलं पदमात्र अपेक्षितं वर्तते। केवलं तत्र वृद्धि पदे वृद्धि संज्ञा यस्य वर्तते आदैच इत्यंशस्य केवलम् आदेङ् इत्यस्य यस्य गुणसंज्ञा भवेत् तादृशं तत्र आदैच इत्यस्य बोधकं यद् वृद्धिपदम् आदेङ् इत्यस्य बोधकं यद् गुणपदं तस्य अनुवृत्ति अत्र नास्ति। केवलं वृद्धिपदस्य केवलं गुणपदस्यैव अनुवृत्ति भवति। अतएव सूत्रार्थे तत्र लिखितं वर्तते यत् गुणवृद्धि शब्दाभ्यां यत् गुणवृद्धि विधीयेते। अतएव शब्दाभ्याम् इति लिखितं वर्तते। अन्यथा किं स्यात् तत्र चेत् तत्र तयोः पदयोः संज्ञावाचिनोः तत्र ग्रहणं स्यात् तर्हि तत्र एतादृशः अर्थः न भवितुमर्हति। एवं रूपेण भाष्यकारः उभयं निवृत्तम् इत्यनेन समाहितं सम्यक्। एवम् अयं विचारः सञ्जातः। अधुना
तत्र अन्यः विचारः कश्चन प्रवर्तते यत् परिभाषायाः यत् स्वरूपम् इको गुणवृद्धि सूत्रस्य तत्र यस्मिन् सूत्रे इकः इति पदम् उपतिष्ठते तत्र कीदृशं स्वरूपं जायते। यथा सूत्रमस्ति सार्वधातुकार्धात्वयोः, तत्र इगन्ताङ्गस्य गुणः स्यात् सार्वधातुकार्धात्वः इति सूत्रार्थः। इगन्ताङ्गस्य गुणः स्यात् यतोहि अत्र अङ्गस्य इत्यधिकारः। इकः इति पदम् अत्र समुपतिष्ठते, तत्र इकः अङ्गस्य गुणः भवति सार्वधातुकार्धातुकः इत्यर्थः सम्पद्यते। इकः इति पदं षष्ठ्यन्तं पदं तत्र विशेषणं भवति। तो येन विधिस्तदन्तस्य इति सूत्रेण अत्र तदन्त विधिर्जायते, तेन इगन्तस्य अङ्गस्य गुणः भवति एवं रूपेण अर्थः जायते। इगन्तस्य अङ्गे इत्युक्ते सम्पूर्णः समुदायः तत्र अपेक्षितः भवति। समुदायस्य गुणः न भवितुम् अर्हति इति कृत्वा तत्र अलोन्त्यस्य इति सूत्रं तत्र आगच्छति। तेन इगन्तस्य अङ्गस्य अन्त्यस्य अलः गुणः भवति इत्यर्थः निष्पद्यते। अत्र भाष्यकारः विचारयति यत् अत्र कीदृशः पक्षः ग्रहीतव्यः। यत् अलोन्त्यस्य इति सूत्रम् अत्र इकः इत्यस्य विशेषणं भवति अथवा अलोन्त्यस्य इति सूत्रम् सूत्रस्य तत्र अपवादः भवति। एवं रूपेण कश्चन पक्षः अत्र विचारणीयः वर्तते इति कृत्वा एतत् अत्र विचारः प्रवर्तते। अतएव भगवान् भाष्यकारः उपस्थापयति किं पुनः अयम् अलोन्त्यशेषः आहुषित अलोन्त्यापवादः किम् एतस्य स्वरूपं वर्तते। प्रश्नः भवति कथं तत्र अलोन्त्यशेषः स्यात्, कथं वा अलोन्त्यापवादः स्यात् इति विषये तावत् विचारणीयं वर्तते। अतएव भाष्यकारः पृच्छति कथं चायं तच्छेषः स्यात्, कथं वा तत् अपवादः। अत्र भाष्यकारः प्रतिपादयति यद्येकं वाक्यं तच्चेदं च अलोन्त्यस्य विधयः भवन्ति इको गुणवृद्धि अलोन्त्यस्य इति ततः अयं तच्छेषः। अर्थात् तत्र किं भवति, यदा विधिवाक्यं प्रवर्तते तस्य विधिवाक्यस्य संस्काराय तत्र परिभाषासूत्राणि संज्ञासूत्राणि आगच्छन्ति। इको गुणवृद्धि इति सूत्रं परिभाषासूत्रं वर्तते, अलोन्त्यस्य इति सूत्रमपि परिभाषासूत्रं वर्तते। सार्वधातुकार्धातुकयोः इति यत् सूत्रं वर्तते तद् विधिसूत्रं वर्तते। एतस्य विधिसूत्रस्य संस्काराय एते उभेपि परिभाषासूत्रे अत्र आगच्छतः। तत्र अत्र किं विशेषणं स्यात्, किं वा विशेषं स्यात्, अथवा कः तत्र उत्सर्गपक्षः, कः अत्र अपवादपक्षः, एवं रूपेण कश्चन विचारः भवितुमर्हति। अयं पक्षः शोभनः वा न शोभनः, साम्प्रतं सः विचारः अत्र नास्ति। केवलं यतोहि भगवान् भाष्यकारः किं करोति, तत्र सिद्धान्तपक्षमपि उपस्थापयति, तत्र अपसिद्धान्तपक्षमपि कदाचित् केवलं तत्र शास्त्रविरोधाय उपस्थापयति। अतएव अयं पक्षः उपस्थापितः यत् अयम् अलोन्त्यशेषः आहोषित अलोन्त्यापवादः।
अत्र कथं भूतः एवं भूतः पक्षः भवति। कैयटः एतस्य सम्यक् विचारं विदधाति। उभयथा संभवात् दोष दर्शनाच्च प्रश्न। उभयथा संभवात् दोष दर्शनाच्च अर्थात पक्षद्वयमपि संभवति, पक्षद्वयेपि दोषः इति विचारे अत्र वर्तते। यतो हि अत्र अंगस्य इति षष्ठी वर्तते, तो अंगस्य गुणः एवं रूपेण अत्र वर्तते षष्ठी निर्देशात्। तो षष्ठ्याः निर्देशात् अत्र अलोन्त्य सूत्र से प्रवृत्ति जायते। षष्ठी निर्दिष्टोन्त्यस्य अलः आदेशः स्यात् एवं रूपेण तत्र वृत्तिः वर्तते। अत्र षष्ठ्याः निर्देशात् अलोन्त्यस्य इति सूत्रस्य उपस्थितिः भवति। एवमेव गुणपदस्य श्रवणात् इकः इति षष्ठ्यन्तस्य पदस्यापि उपस्थितिर्जायते। अतः अत्र कः अत्र विशेष रूपेण उपस्थिते, किंच विशेषण रूपेण उपतिष्ठते एवं रूपेण तत्र विचारः जायते। अत्र यदा पूर्वं तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते, तदा इका तत्र अंगं विशेष्यते, इगन्ताङ्गस्य गुणः भवति एवं रूपेण तादृशं स्वरूपं जायते। अनन्तरं तत्र अलोन्त्यस्य इति सूत्रम् आगच्छति। तेन इगन्तस्य अंगस्य अन्तस्य अलः गुणः भवति एवं रूपेण कश्चन अर्थः तत्र जायते। अनेन किम् आयातम्? अनेन आयातं यत् इकः इति यद् वर्तते पदं तत् अलोन्त्यस्य इत्यस्य विशेषणं भवति। अतएव अत्र प्रदीपकारः कथयति तदा सः अस्य शेषः भवति। सः इकः इति षष्ठ्यन्तं पदं शेषः विशेषणं यस्य इति तच्छेष एव रूपेण तच्छेषपक्षः अत्र जायते। यदा तु अंगस्य इति षष्ठ्याः सत्वात् पूर्वं तत्र अलोन्त्यस्य इति सूत्रम् उपतिष्ठते, अनन्तरं तत्र इकः इति पदम् उपतिष्ठते, तदा अंगस्य अन्त्यस्य इकः गुणः भवति एवं रूपेण कश्चन अर्थः निष्पद्यते तस्य सूत्रस्य। अस्यां स्थितौ अलोन्त्यस्य इति विशेषणं भवति इकः इति। अयं पक्षः यः भवति सः अपवादपक्षः भवति एवं रूपेण कश्चन तच्छेषपक्षः इति स्वीकृतः। यदि तच्छेष इति शब्दे तत्र बहुव्रीहिसमासः अपि भवति। सः शेषः विशेषणं यस्य तच्छेषः तस्य शेषः हि तच्छेषः। तो यदा अंगस्य इत्यस्य पूर्व अलोन्त्यस्य इत्यस्य उपस्थितिर्भवति, अनन्तरं तत्र गुण इति पश्चात् इकः इति उपस्थितिः भवति, तेन अत्र अंगस्य अन्त्यस्य अवयवः यः इक् तस्य गुणः भवति रूपेण अर्थः सम्पद्यते। तदा तस्य शेषः तच्छेषः इति पक्षः भवति। एवं रूपेण तच्छेषपक्षस्य उपस्थापनम् अत्र जायते। अयं पक्षः तत्र सम्यक्तया तत्र इकोगुणवृद्धि इति सूत्रे एव तत्र प्रौढमनोरमायाम् अथ च शब्दरत्ने उपस्थापितः वर्तते सम्यक् तत्र व्याख्यातश्च। एतस्मिन् विषये भाष्यकारः तत्र विचारे, यद्यपि अत्र भूयान् विचारः उद्योतकारस्य वर्तते, किन्तु तद्व्याख्यानम् अधिकं स्यात् इति कृत्वा केवलं भाष्यविषयेपि चिन्तनम् अस्माभिः क्रियते। कश्चात्र विशेषः भवतु न, तत्र अंगस्य इति विषये षष्ठ्यन्तं पदं श्रुत्वा पूर्वम् इकः इति पदस्य उपस्थानं स्यात् अथवा लोन्त्यस्य इति सूत्रस्य तत्र उपस्थितिः स्यात्। पूर्वं यदा
इको गुणवृद्धि इति सूत्रस्य उपस्थितिः भवति कः इति षष्ठ्यन्तं तत्र उपतिष्ठते तर्हि गन्तस्याङ्गस्य अन्त्यस्य अलः गुणः भवति इत्यर्थः जायते। यदा पूर्वम् अलुन्त्यस्य इति सूत्रम् उपतिष्ठते तर्हि अङ्गस्य अन्त्यस्य अलः अवयवः यः इक् तस्य गुणः भवति एवं रूपेण अर्थः जायते। भवतु नाम कश्चनपि अर्थः कात्र हानि को वा विशेषः इति कश्चन प्रश्नः भवति। एतस्मिन् विषये तत्र कात्यायनः कथयति वृद्धिगुणावलोन्त्यस्येति चेन् मिदि मृजि पुगन्त लघूपधर्चि दृशि क्षिप्र क्षुद्रेष्व इग्रहणम् इति। अर्थात यदा अलोन्त्यस्य गुणवृद्धि विषय गुणविषयेपि वृद्धि विषये यदा वृद्धि विधानं तथैव वर्तते यतो हि तत्र लिखितं वर्तते गुणवृद्धि शब्दाभ्यां यत् गुणवृद्धि विधीयते एवं रूपेण तत्र कुत्रापि वृद्धेः विधानं स्यात् गुणस्य विधानं स्यात् सर्वत्र अलोन्त्यस्य इत्यस्य सम्बन्धः अत्र तच्छेष पक्षः श्रीयते चेत् तर्हि अत्र मिदेर गुणः मृजेर वृद्धि पुगन्त लघुपधस्य च एवं रूपेण तत्र एतेषु स्थलेषु एवं तत्र दोषः स्यात् तस्य दोषस्य निवृत्तये तत्र अयं तच्छेष पक्षः नाश्रणीयः इति कश्चन तत्र विचारः तत्र सम्यक्तया भाष्यकारः एतस्य व्याख्यानं ददाति उच्यते चेत् वृद्धिगुणावलोन्त्यस्य इति चेन् मिदि मृजि पुगन्त लघूपधर्चि दृशि क्षिप्र क्षुद्रेषु इग्रहणं कर्तव्यम्। अर्थात पृथक्तया इग्रहणं करणीयम् अन्यथा अत्र न स्यात्। यदा मिदेर् गुणः अत्र इकः इति मिदेर् इकः गुणः एवं रूपेण तत्र सूत्रं करणीयं स्यात्। यतो हि अत्र तत्र तच्छेष पक्षे इति स्वीकारे कदाचित् तत्र अलोन्त्यस्य इत्यस्य उपस्थितिः स्यात् कदाचित् इका इत्यस्य उपस्थितिः स्यात्। तो तत्र यदा तत्र द्वितीयः पक्षः चेदुच्यते यत् अंगस्य अंतस्य इका एतस्मिन् पक्षेपि अथवा इगन्तस्य अंगस्य अंतस्य अलः एतस्मिन् पक्षे पक्षद्वयेपि मिदेर् गुणः अत्र गुणविधानं न भवितुमर्हति एवं मृजेर् वृद्धि इत्यत्र वृद्धिविधानं न भवितुमर्हति। तर्हि किं करणीयं मिदेरिकः गुणः रिको गुणः मृजेरिको वृद्धिः एवं रूपेण सूत्रं करणीयं स्यात् अर्थात् तत्र इग्रहणं करणीयम्। अतएव लिखितम् अत्र वर्तते इक इति वक्तव्यम् अनन्त्यत्वाद् हि न प्राप्नोति यतो हि अत्र इक अन्त्यं नास्ति तर्हि अत्र एतस्य प्राप्तिरेव न स्यात् मिदेर् गुण इत्यस्य यतो हि यत्रापि गुणपदं वर्तते अत्रापि वृजेर् वृद्धि इत्यत्र वृद्धिपदं वर्तते तो अत्र किं रूपं स्यात् यथा मिदेर् गुणः अत्रापि तु अंगस्य इत्यधिकारः तर्हि अंगस्य मिदे तत्र इगन्तस्य अंगस्य मिदः अन्त्यस्य गुणः स्यात् अन्त्यस्य अलः गुणः स्यात्। अत्र इगन्तस्य इगन्ताङ्गम् एव नास्ति यदा इगन्तम् अङ्गमेव नास्ति तर्हि तत्र गुणविधानं कथं स्यात् एवं वृद्धिर्वृद्धि वृद्धिविधानं कथं स्यात्। अतः इक इति पृथक्तया वक्तव्यम्। तेन अंगसंज्ञकस्य मिदेः यः इक् तस्य गुणः भवति एवं मृजेः यः इक् तस्य वृद्धिर्भवति एवं रूपेण तत्र अर्थः भवेत्। एवमेव पुगन्तलघुपदस्य इत्यत्रापि गुणः तत्रापि इकः इति वक्तव्यं यतो हि पुगन्तस्य लघुपदस्य चाङ्गस्य अत्रापि इगन्तस्य अङ्गस्य इति रूपं स्यात् इगन्तस्य अभावात् एतत् सूत्रं व्यर्थं स्यात्। अतः तत्रापि इकः इति कथनीयं पुगन्तस्य लघुपदस्य चाङ्गस्य इकः गुणः स्यात् एवं रूपेण तत्र करणीयम्। एवमेव ऋच्छेर् लिटि गुणः अत्रापि ऋच्छ धातोः यः इक् सः अन्त्यः नास्ति
अतः अत्रापि गुणः न भवितुमर्हेत्। फलतः अत्रापि इकः इति वक्तव्यम्। अनन्त्यत्वादि अत्र न प्राप्नोति। एवमेव तत्र रीदृशोऽङि गुणः, एतस्मिन् तत्र दृशधातुः वर्तते। दृशधातुः अपि तत्र यः इक वर्तते सः अन्त्यः नास्ति, अपि तु तत्र उपधायां वर्तते, अतः तत्रापि दोषः वर्तते। अर्थात् तत्रापि गुणः न स्यात्। अर्थात् एतानि सूत्राणि सर्वाणि व्यर्थानि स्युः। एवमेव अपरं सूत्रं वर्तते क्षिप्रक्षुद्रयोर्गुणः। तो क्षिप्रक्षुद्र इति उभयत्र यः इक वर्तते सः तत्र उपधायां वर्तते, अन्ते नास्ति। अस्मात् हेतु अत्रापि गुणः प्राप्तिर्न स्यात्। फलतः अत्रापि इकः इति वक्तव्यम्। एवं रूपेण भाष्यकारः अनेकान् दोषान् अत्र दत्तवान्। अर्थात् मिदेर्गुणः, मृजेर्वृद्धिः, उगन्तलघुपधस्य च, ऋच्छेर्लिटि गुणः, रीदृशोऽङि गुणः, क्षिप्रक्षुद्रयोर्गुणः, एतानि एवं भूतानि सूत्राणि सन्ति। यत्र तच्छेषपक्षस्वीकारे अत्र एतेषां सूत्राणां व्यर्थता स्यात्, अथवा तत्र इक इति पदस्य तत्र योजनीयं भवेत्। फलतः एतेषु तत्र दोषेषु सत्सु अयं तच्छेषपक्षः नादरणीयः इत्येवं रूपेण एकं दूषणं दत्तं वर्तते। अपरं च दूषणं दत्तं वर्तते। किञ्च तत् सर्वादेशप्रसङ्गश्चानिगन्तस्य। अपरमपि दूषणं वर्तते। सर्वादेशश्च गुणः अनिगन्तस्य प्राप्नोति याता वाता इति। अर्थात् तत्र यदा तत्र सर्वादेशश्च गुणः अनिगन्तस्य प्राप्नोति। अनिगन्तः यः शब्दः यथा याता वाता इति वर्तते। यदा तत्र एते तत्र किं स्यात्, अत्र इकः इति पदं तत्र स्यादेव नहि। फलतः यथा या प्रापणे धातुः वर्तते, वा गतिगन्धनयोः हि धातुः वर्तते, अत्र त्रिच प्रत्यय कृते डौल् त्रिच इति सूत्रेण त्रिच प्रत्ययः क्रियते। या त्रि वा त्रि इत्यवस्थायां त्रित्यसार्धातुक संज्ञायां जातायाम् अत्र सार्धातुके परे या घटकस्य आकारस्य वा घटकस्य आकारस्य अत्र गुणः स्यात्। तत्र अनिगन्त तत्र इकः इति इकः इत्यस्य सम्बन्धाभावात्। प्रश्नः भवति किं कारणं, कथं स्यात् अत्र? उच्यते अलोन्त्यस्य इति षष्ठी। षष्ठी चैव हि अन्त्यम् इकम् उपसक्रान्ता अंगस्य इति च स्थानषष्ठी। तद्यदि इदानीम् अनिगन्तम् अंगम तस्य गुणः सर्वादेशः प्राप्नोति। अर्थात अलोन्त्यस्य इति षष्ठी वर्तते। षष्ठी या वर्तते तो अन्त्यम् इकम् उपसंक्रांता। तो अन्त्यम् इकम् उपसंक्रांता अर्थात यत्र अन्त्यम् इकः नास्ति तर्हि तद् अव्ययः केवलम् अंगस्य इति स्थानषष्ठे सत्वात् तत्र किं स्यात्, अनिगन्तं यद अंगम तस्यापि गुणः स्यात्, सर्वादेशश्च तत्र सः प्राप्नुयात्। अर्थात संपूर्णस्य या स्थाने संपूर्णस्य वा स्थाने अत्र गुणः स्यात् इति तत्र भगवान् वार्तिककारः एवं भूतः। अपरः तत्र दोषः अत्र दोषम् उपस्थापितवान्। भाष्यकारः कथयति सर्वादेशप्रसक्तानिगन्तस्य इति यः दोषः उपस्थापितः सः दोषः नास्ति, नैष दोषः। यथेव हि अलोन्त्यस्य इति षष्ठी अन्त्यम् इकम् उपसंक्रांता एवं अंगस्य इत्यपि स्थानषष्ठी। तद् यदि इदानीम् अनिगन्तम् अंगम तत्र षष्ठ्येव नास्ति, कुतो गुणः कुतः सर्वादेशः इति अयं विचारः अत्र उपस्थापितः। तात्पर्यं किमस्ति, यत यदेव अलोन्त्य इति षष्ठी, अर्थात अंगस्य इति षष्ठी वर्तते। अंगस्य इत्यस्य षष्ठ्याः सत्वात् अत्र अलोन्त्यस्य इति उपस्थितिः भवति।
अंत्यम इकम उपसंक्रांता, अर्थात यत्र अंत्यम इकम वर्तते तत्र वेतस्य प्रवृत्ति स्यात्, यतो हि अत्र गुण शब्दस्य श्रवणात् वृद्धि शब्दस्य वा श्रवणात् तत्र इका इति पदं तत्र उपतिष्ठते एव, किन्तु अंगस्य इत्यत्रापि स्थान षष्ठी वर्तते। तद यदि इदानीम अनिगंतम अंगम, तो अनिगंतम अंगम यद वर्तते तत्र षष्ठेव नास्ति। यदा षष्ठी नास्ति तदा गुणः तत्र सर्वादेशः कथं प्राप्नुयात् इति अत्र विचारः। यतो हि यदा अंगस्य इति षष्ठी उच्चरिता भवति तदैव अन्त्यम अलम अत्र नीयते, अन्यत्र न नीयते इत्येव सर्वादेशस्य प्रसंगः न भवितुमर्हति। एवं रूपेण अयं पक्षः भगवता भाष्यकारेण निराकृतः। एतस्य विषये अपरोपि भूयान् विचारः वर्तते, तस्य विषये वयं श्वः चिन्तनं कर्ता स्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।